कि बदलने को तो इन आँखों के मंजर कम नहीं बदले, तुम्हारी याद के मौसम हमारे गम नहीं बदले। तुम अगले जन्म में मुझसे मिलोगे तब तो मानोगे, जमाने और सदी की इस बदल में हम नहीं बदले। आयुर्वेद मिलना, भगवान चरक का सानिध्य मिलना, उनका पारायण करने को मिलना, ये शायद हमारा जन्मों जन्म की तपश्चर्या है, जन्मों जन्म का हमारा कर्मों का फल है कि हमें ये भाग्य मिला है। और ये हमारी चाहत है कि ना केवल इस जन्म में बल्कि आने वाले अनेकों अनेक जन्म तक हमें महर्षि चरक जैसे आप्त ऋषियों का सानिध्य हमेशा मिलते रहे और उनकी अनुकंपा से हम पूरे विश्व पर एक अपनी करुणा की दृष्टि और करुणा की शिफा जो है वो बरसाते रहे। मैं वैद्य मयूर सुराना पारायण की इस कड़ी में आप सभी का स्वागत करता हूँ, वैद्य समूहों का। आज हम जो पारायण करने जाएंगे वो है चरक विमान स्थान अध्याय 8वां और चरक शारीर स्थान पहला अध्याय। आज हम 2 ही अध्याय देखने वाले हैं क्योंकि ये दोनों ही बड़े अध्याय हैं। तो आइए, तन मना भुंजित जिस प्रकार होता है कि तन और मन एक जगह पर डालकर भोजन करना चाहिए, वैसे ही तन और मन, तन एकदम स्थिर और मन भी उसी तरह पारायण में भक्ति में स्थिर तन्मय होकर हम ये पारायण को शुरुआत करते हैं आत्मरक्षा स्तोत्र के साथ। कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्रन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृतः। पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानम् अपानन्ते पर्जन्या परिरक्षतु। उदानं विद्युतः पान्तु समानं स्तनयित्नवाः बलम् इन्द्रो बलपतिर्मनुर्मन्ये मतिं तथा। कामांस्ते पान्तु गन्धर्वाः सत्वम् इन्द्रो अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं। चक्षु सूर्यो दिशश्रोत्रे चन्द्रमः पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव। ऋतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानिते पान्तु देहं तव वसुन्धरा। वैश्वानरश्शिरः पातु विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ। एता देहे विशेषेण तव नित्या हि देवताः। एतास्त्वां सततं पान्तु दीर्घमायुरवाप्नुहि। स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां। स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवासेन्द्रगाः। पितामहः कृता रक्षा स्वस्ति आयुर्वर्धतां तव। ईतयस्ते प्रशाम्यन्तु सदा भव गतव्यथः इति स्वाहा। एतैर्वेदात्मकैर्मन्त्रैः कृत्या व्याधिविनाशनैः मयैव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि। अष्टमोऽध्यायः। अथा तो रोगभिषग्द्वितीयं विमानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। बुद्धिमानाम् आत्मनः कार्यगुरुलाघवं कर्मफलम् अनुबन्धं देशकालौ च विदित्वा दर्शनादिभिर्यशो बुभुषुः शास्त्रम् एव आदितः परीक्षेत्। विविधानि हि शास्त्राणि भिषजां प्रचरन्ति लोके तत्र यन्मन्येत् सुमहरुद्य शशिध्वीर पुरुषा सेवितम् अर्थबहुलम् आप्त जनपूजितं त्रिविध शिष्य बुद्धिहितम् अपगत पुनरुक्त दोषमार्षं सुप्रणीत सूत्रभाष्य संग्रहकं स्वधारमणा अवपतित शब्दम अकष्ट शब्दम पुष्पकालाभिधानं क्रमागत अर्थम अर्थतत्व विनिश्चय प्रधानम संगात अर्थम संकुल प्रकरणम आशु प्रबोधकम लक्षणवच्च उदाहरणवच्च तद अभिप्रपद्येत शास्त्रम हि एवं विधम अमल इवादितस्तमो विधूय प्रकाशयति सर्वम्। ततो अनन्तरम् आचार्यं परीक्षे तद्यथा पर्यवदात् श्रुतं परिदृष्टकर्मणा दक्षं दक्षिणं शुचिं जित हस्तम् उपकरणवन्तं सर्वेन्द्रियोपपन्नं प्रकृतिज्ञं प्रतिपत्तिज्ञं उपस्कृतविद्यम् अनअहङ्कृतम्
अनसूयकम् अकोपनं क्लेशक्षमं शिष्यवत्सलम् अध्यापकं ज्ञापन समर्थं च इति। एवं गुणो हि आचार्यः सुक्षेत्रवम् आर्तवो मेघ इव शस्य गुणैः सुशिष्यम् आशुवैद्यगुणः सम्पादयति। तम उपसृत्यारि आधाधियुष पुरुष चरेद इवच्च चरद अग्निवच्च देववच्च राजवच्च पितृवच्च भर्तृवच्च प्रमत्ताः। ततस्तत्प्रसादात् कृत्स्नं शास्त्रम् अधिगम्य शास्त्रस्य दृढतायाम् अभिधानस्य सौष्ठवे अर्थस्य विज्ञाने वचनशक्तौ च भूयो भूयः प्रयतेत सम्यक्। तत्र उपायान् अनुव्याख्यास्यामः। अध्ययनम् अध्यापनं तद्विद्य सम्भाषा च इति उपायाः। तत्र अयम् अध्ययनविधिः कल्यः कृतक्षणाः प्रातः उत्थाप उपविशं वा कृत्वा आवश्यकम् उपसृष्योदकं देवर्षि गो ब्राह्मण गुरु वृद्ध सिद्धाचार्येभ्यो नमस्कृत्य समे शुचौ देशे सुखोपविष्टो मनःपुरस्सराभिर्वाग्भिः सूत्रम् अनुकामन् पुनरावर्तयेत् बुद्ध्वा सम्यक् विषयार्थतत्त्वं स्वदोषपरिहारार्थं परदोषप्रमाणार्थं च एवं मध्यं दिने अपराह्ने रात्रौ च शश्वत् अपरिहापयन् अध्ययनम् अभ्यस्येत् इति अध्ययनविधिः। अथ अध्यापनविधिः। अध्यापने कृतबुद्धिराचार्यः शिष्यम् एव आदितः परीक्षेत् तद्यथा प्रशान्तम् आर्यप्रकृतिकं शूद्रकर्मणा मृजुचक्षुर्मुखनासावंशं तनुरक्तविशद जिह्वम् अविकृतदन्त औष्टमिन्मिनं धृतिमन्त मनःकृतं मेधाविनं वितर्कस्मृतिसम्पन्नम् उदारसत्त्वं तद्विद्यकुलजम् अथवा तद्विद्यवृतं तत्त्वाभिनिवेशिनम् अव्यङ्गम् अव्यापन इंद्रियं निभृतम् अनुद्धतम् अर्थतत्वभावकम् अकोपनम् अव्यवसनिनं शील शौच आचार अनुराग दाक्ष प्रादक्षिण्य उपपन्नम् अध्ययन अभिकामम् अर्थविज्ञाने कर्मदर्शने च अन्य कार्यं लुब्धमन अनलसं सर्वभूत हितैषिणम् आचार्य सर्वानुशिष्ट प्रतिरक्तम् अनुरक्तं च एवं गुणसम्पन्नम् उदितम् अध्याप्यम आहु। एवं विधम अध्ययनार्थिनम् उपस्थितम् आरिराधाधियुषाभाचार्यान् अनुभाषेत। उदगयने शुक्लपक्षे प्रशस्त्याहानि तिष्यहस्तश्रवण अश्वयुजामन्यतमेन नक्षत्रेण योगमुपगते भगवती शशिनि कल्याणे कल्याणे च करणे मैत्रे मुहूर्ते मुण्डाः कृतोपवासाः स्नाताः काषाय वस्त्रसंवीताः सगन्धहस्ताः समिधो अग्निमाज्यम् उपलेपेन मुदकुंभान माल्यादाम आदि परिहरण्य हेमर जतमणि मुक्ता विद्रुम क्षोम परिघीन कुशलार्जा सर्षपाक्षांश शुक्लानि सुमनांसि ग्रथिताग्रहितानि मेध्यान् भक्ष्यान् गंधांश घृष्टानादापयोपतिष्ठ सेवयति स तथा कुर्यात्। तम उपस्थित मानाज्ञाय समे शुचौ देशे प्राक्प्रवणे उदकप्रवणे वा चतुष्की कुमात्रं चतुस्रं स्थण्डिलं गोमय उदकेन उपलिप्तं कुशास्तीर्णं सुपरिहितं परिधिभिश्च चतुर्दिशं यथोक्त चंदन उदक कुंभ क्षोम हेम हिरण्यरजतमणि मुक्ता विद्रुम अलंकृतं मेध्य भक्ष गंध शुक्ल पुष्प लाज सर्षपातक्षो सर्षपाक्षतोपशोभितं कृत्वा तत्र पालिशिभिरै अंगेर्दिभिर औदम बिरिभिर्भा माधुकीर्भिर्वा समिद्भिरग्निभिरग्निम् उपसमाधाय प्राङ्मुखः शुचिर अध्ययन विधिम् अनुविधाय मधुसर्पिभ्यां त्रिस्त्रिर्जुर्हुयात् अग्निमाशिः संप्रयुक्तैर्मन्त्रैर् ब्रह्मणाम् अग्निः धन्वन्तरिं प्रजापतिम् अश्विनाविन्द्रमृषिंश्च सूत्रकारण अभिमन्त्र्यमाणाः पूर्वं स्वाहेति। शिष्यैश्च अनावलम्येत हुत्वा च प्रदक्षिणम् अग्निम् अनुपरिक्रामेत् परिक्रम्य ब्राह्मणान् स्वस्ति वाचयेत् भिषजश्च अभिपूजयेत्। अथ एनम् अग्निसकाशे ब्राह्मणा सकाशे भिषक सकाशे च अनुशिष्यात् ब्रह्मचारिणा श्मश्रुधारिणा सत्यवादिना अंसादेन मेध्यस्विनां निर्मत्यसेराण शस्त्रधारिणा च भवितव्यं न च ते मद्वचनात् किंचित् कार्यं स्यात् अन्यत्र राजद्विषात् प्राणहरात् द्विपुलात् अधर्म्यात् अनर्थ संप्रयुक्तादर्थात् मदर्पणेन मत्प्रधानेन मदधीनेन मत्प्रियहितानुवर्तिना च शश्वद्भितव्यं पुत्रवद आसवदर्थिवच्चोपचारता अनुवस्तव्यो अहम् अनुत्सेकेन अवहितेन अन्यमनसा
विनीतेन अवेक्षावेक्षकारिणा अनसूयकेन चाभ्यनुज्ञातेन परविचरितव्यम् अनुज्ञातेन परविचरता पूर्वं गुरुवर्थोपहरणे यथाशक्तिं प्रयतितव्यं कर्मसिद्धिम् अर्थसिद्धिं यशोलाभं प्रेत्य च स्वर्गमिच्छता त्वक्या गो ब्राह्मणम् आदौ कृत्वा सर्वप्राणभृतां शर्माशासीत व्यमहरण हरुत्तिष्ठिता च उपविशता च सर्वात्मना च अतुराणाम् आरोग्याय प्रयतितव्यं जीवित हेतोरपि चातुर्भ्यो नाभिद्रोग्धव्यं मनसापि च परस्त्रियो न अभिगमनीयं यास्तथा सर्वमेव परस्वं निभृतवेषपरिच्छेदेन भवितव्यम् अशौण्डेन आपापेन आपासहायेन च श्लक्ष्णशुक्लधर्मशर्म्य धन्य सत्यहित मितवचसा देशकालविचारिणा स्मृतिमता ज्ञान उत्थान उपकरणसम्पत्स्तु नित्यं यत्नवता च न च कदाचित् राजदुष्टानां राजद्वेषिणां वा महाजनदुष्टानां महाजनद्वेषिणां वापि औषधमनुविधातव्यं तथा सर्वेषाम् अत्यर्थविकृतदुष्ट दुःखशील आचार उपचाराणां मन पवाद प्रतिकाराणां मुमूर्षूणां च तथैवासन्निहितेश्वराणां स्त्रीणाम् अध्यक्षाणां वा न च कदाचित् स्त्रीदत्तम् अभिशमादातव्यम् अनुज्ञातं भर्त्रा अथवा अध्यक्षेण आतुरकुलं चाणुप्रविशता विदित एतान् अनुमत प्रविशिना सार्धं पुरुषेण सुसंवितेन अवाक्षिरसा स्मृतिमता स्थिनिमितेनावेक्षावेक्ष मनसा सर्वम् आचारता सम्यक् अनुप्रवेष्टव्यम् अनुप्रविश्य च वाक्मनोबुद्धि इन्द्रियाणि न क्वचित् प्राणिघातव्या अन्यत्र आतुर उपकारार्थात् आतुरगतेषु अन्येषु वा भावेषु न च आतुरकुल प्रवृत्तयो बहिनिश्चारयितव्यः रासितं च आयुषः प्रमाणम् आतुरस्य जानतापि त्वया न वर्णयितव्यं तत्र यत्र उच्यमानम् आतुरस्य अन्यस्य वाप्योपघाताय सम्पद्यते ज्ञानवता अपि च न अत्यर्थम् आत्मनो ज्ञाने विकथितव्यम् आप्तादपि हि विकथमानाद् अत्यर्थं बुद्धिजनयति अनेके न च एव हि अस्ति सुतराम् आयुर्वेदस्य पारम् तस्माद् अप्रमत्ताः शश्वत् अभियोगम् अस्मिन् गच्छेत् एतच्च कार्यम् एवं भूयश्च वृत्त सौष्ठवम् अनसूयता परेभ्यो अप्यागमयितव्यं कृत्स्नो हि लोको बुद्धिमताम् आचार्यः शत्रुश्च अबुद्धिमताम् अतश्च अभिसमीक्ष्य बुद्धिमता अभिस्त्रयापि धन्यं यशस्यम् आयुष्यं पौष्टिकं लोक्यम् अभ्योपदिशितो वचः श्रोत्रम् अव्यम् अनुविधातव्यं चैति अतः परमिदं ब्रूयात् देवता अग्नि द्विज गुरु वृद्ध सिद्ध आचार्येषु ते नित्यं सम्यक् वर्तितव्यं तेषु ते सम्यक् वर्तमानस्यायाम् अग्निः सर्वगन्धरस रत्नबीजानि यथेरिताश्च देवताः शिवाय स्युः अतो अन्यथा वर्तमानास्य शिवाय इति एवं ब्रुवति च आचार्य शिष्यः तथा इति ब्रूयात् यथा उपदेशं च कुर्वन्यध्याप्यः अतो अन्यथा तोणाध्याप्यः अध्याप्यम् अध्यापयन् हि आचार्यो यथोक्तैः च अध्यापनफलैः योगम् आप्नोति अन्यैश्च अनुक्तैः श्रेयस्करैः गुणैः शिष्यमताम् आत्मनं च युनक्ति इति अध्यापन विधिरुक्तः संभाषण विधिमत ऊर्ध्वं व्याख्यास्यामः भिषग्भिषजा सह संभाषेत् तद्विद्य संभाषा हि ज्ञान अभियोग संहर्षकारी भवति वैशारद्यम् अपि च अभिनिर्वर्तयति वचनशक्तिमपि च आधत्ते यशश्च अभिदीपयति पूर्वश्रुते च संदेहवतः पुनः श्रवणात् श्रुत संशयम् अपकर्षति श्रुते च असंदेहवतो भूयो अध्यवसाय अभिनिर्वर्तयति अश्रुतम् अपि च क्वचित् अर्थं श्रोत्र विषयम् आपादयति यत् आचार्यः शिष्याय शुश्रूषवे प्रसन्नः क्रमेण उपदिशति गुह्याभिमतम् अर्थजातं तत् परस्परेण सहजल्पनपिण्डेन विजिगीषुराः संहर्षात् तस्मात् तद्विद्य संभाषाम् अभिप्रशंसन्ति कुशलाः द्विधा तु खलु तद्विद्य संभाषा भवति संधान संभाषा विगृह्य संभाषा च तत्र ज्ञान विज्ञान वचन प्रतिवचन शक्ति संपन्ना कोपणेन अनुपस्कृत विद्येन अनुसूयकेन अनुनेयेन अनुनयकोविदेन क्लेश क्षमेण प्रिय संभाषणेन च सह संधाय संभाषा विद्यते तथा विधेन सह कथयेन विस्रब्धाः कथयेत् पृच्छेदपि च विस्रब्धाः पृच्छते च अस्मै विस्रब्धाय विशदम् अर्थं ब्रूयात् न च निग्रहभयादुद्विजेत् निगृह्य चयनं न रुष्येत न च परेषु विकथेत् न च मोहाद् एकान्तग्राही स्यात् न च अविदितम् अर्थम् अनुवर्णयेत् सम्यक् च अनुनयेत् तत्र च अवहितः स्यात् इति अनुलोम संभाषा विधिः
अत ऊर्ध्वम् इतरेण सह विगृह्य सम्भाषायां जल्पेच्छ्रस्यया योगम् आत्मनः पश्यन् प्रागेव च जल्पाजल्पान्तरं परापरावन्तरं परिषद्विद्येशेषांच सम्यक् परीक्षेत्। सम्यक् परीक्षा हि बुद्धिमतां कार्यप्रवृत्तिनिवृत्तिकालौ शंसति। तस्मात् परीक्षाम् अभिप्रशंसन्ति कुशलः परीक्षमाणस्तु खलु परावरान्तर अभिमान जल्पगुणान् श्रेयस्करान् दोषवतश्च परीक्षेत् सम्यक्। तद्यथा श्रुतं विद्यानं धारणं प्रतिभानं वचनशक्तिरिति एतान् गुणान् श्रेयस्करान् आहुः। इमान् पुनः दोषवतः तद्यथा कोपणत्वं वैशारद्यं भीरुत्वम् अधारणत्वम् अभितत्वम् इति एतान् गुणान् गुरुलाघवताः परस्य च एवम् आत्मनश्च तुल्येत्। तत्र त्रिविधः पराः सम्पद्यते प्रवरः प्रत्यवराः समो वा गुणविनिक्षिपेतः न तु एव कारस्नेन। परिषत्तु खलु द्विविधा ज्ञानवती मूढपरिषश्च स एव द्विविधा सति त्रिविधा पुनरेण कारणविभागेन सुहृत्परिषत् उदासीनपरिषत् प्रतिनिविष्टपरिषच्चेति। तत्र निविष्टायां परिषदि ज्ञान विज्ञान वचन प्रति वचन शक्ति संपन्नायां मूढ़ायां वा न कथंचित् केनचित् सह जल्पो विधीयते। मूढ़ायां तु सूर्युत् परिशुद्ध उदासीनायां वा ज्ञान विज्ञान वचन प्रति वचन शक्तिरान्तरेण अन्यदपि दीप्तयशसा महाजन विधि विद्वेष्टापि सह जल्पो विधीयते। तद्विधेन च सह कथयता आविरुद्धिर दीर्घसूत्र संकुलेर्वाक्यदण्डकैः कथयितव्यम्। अतिरुष्टं मुहुर्मुहुर् उपहसता परं निरूपयता च पर्श दमाकारेर ब्रुवताश्च अस्य वाक्यावकाशो च न देयं। कष्ट शब्दं च ब्रुवता वक्तव्यो न उच्यते अथवा पुनः हीनं ते प्रतिज्ञा इति। पुनश्चाहुर्यमाणाः प्रतिवक्तव्याः परिसंवत्सरो भवान् शिक्षस्व तावत् न त्वया गुरुरुपासितो नूनम् अथवा पर्याप्तम् एतावत्ते सकृदपि हि परिक्षेपिकं निहतम् आहुरिति नास्य योगाः कर्तव्याः कथंचित् अपि एवं श्रेयसा स विगृह्य वक्तव्यमिति आहुरेके न तु एवं जायसा सह विग्रहं प्रशंसन्ति कुशलाः। प्रत्यवरेण तु सह समानाभिमतेन वा विगृह्य जल्पता सुहृत्परिषदि कथयितव्यम् अथवा अप्यौदासीन परिषद्य वधान श्रवण ज्ञान विज्ञान उपधारण वचन प्रतिवचन शक्ति संपन्नायां कथयता च अभिहितेन परस्य साद्गुण दोष बलम् अवेक्षितव्यं। समवेक्ष्य च यत्र एनं श्रेष्ठं मन्येत् नास्यं तत्र जल्पं योजयेत् अनाविकृष्टम् अयोगं कुर्वन्। यत्र तु एनम् अवरं मन्येत् तत्र एव एनम् आशु निगृह्णीयात्। तत्र खलु इमे प्रत्यवराणाम् आशु निग्रहे भवत्योपायः। तद्यथा श्रुतहीनं महता सूत्रपाठेन अभिभवेत् विज्ञानहीनं पुनः कष्टशब्देन वाक्येन वाक्यधारणाहीनमा विद्ध दीर्घसूत्र संकुलैर्वाक्यदण्डकैः प्रतिभाहीनं पुनर्वचन अनेक विधेन अनेकार्थवाचिन वचनशक्तिर्हीनम् अर्धोक्तस्य वाक्यस्य क्षेपेन अविशारदम् अपत्रपणेन कोपणम् आयासनेन भीरुं वित्रासनेन अनावहितं नियमनेन इति। एवं एतैः उपायैः परम अवरम अभिभवेत् शीघ्रम्। तत्र श्लोकौ विगृह्य कथयेत्युक्त्यां युक्तं च न निवारयेत् विगृह्य भाषा तीव्रं हि केषाञ्चित् द्रोहमावहेत् नाकार्यमस्ति क्रुद्धस्य न आवाच्यम् अपि विद्यते कुशलानभिनिन्दन्ति कलहं समितौ सताम् एवं प्रवृत्ते बाधे कुर्यात्। प्रागेव तावदिदं कर्तुं यतेत् सन्धाय परषादाप्यनभूतम् आत्मनः प्रकरणम् आदेशयितव्यम्। यद्वा परस्य भृशदुर्गं स्यात् पक्षम् अथवा परस्य भृशं विमुखमानयेत परिषदि च उपसंहितायाम् अशक्यमस्माभिर्विक्तुम् एषेव ते परिशिष्टे यथेष्टं यथा योगं यथाभिप्रायं वादं वादमर्यादाञ्च स्थापयिष्येति युक्त्वा तूष्णीमा आसीत्। तत्र इदं वादमर्यादा लक्षणं भवति इदं वाच्यम् इदम् अवाच्यम् एवं पराजितो भवति इति। इमानि तु खलु पदानि भिषग्वादमार्गज्ञानार्थम् अधिगम्यानि भवन्ति। तद्यथा वादाः द्रव्यं गुणाः कर्म सामान्यं विशेषः समवायः प्रतिज्ञा स्थापना प्रतिष्ठापना हेतु दृष्टान्तः उपनयः निगमनम् उत्तरं सिद्धान्तः शब्दः प्रत्यक्षम् अनुमानम् ऐतिह्यम् औपम्यं संशयः प्रयोजनं सव्यभिचारं जिज्ञासा व्यवसायः अर्थप्राप्तिः संभवः अनुयोज्यम् अनुयोगः प्रत्यनुयोगः वाक्यदोषः वाक्यप्रशंसाः छलम् अहेतुः
अतीतकालम् उपालम्बः परिहारः प्रतिज्ञाहानि अभ्यनुज्ञा हेत्वन्तरम् अर्थान्तरं निग्रहस्थानम् इति। तत्र वादो नाम स यत् परेण सह शास्त्रपूर्वकं विगृह्य कथयति स च द्विविधः संग्रहेण जल्पः वितण्डा च। तत्र पक्षाश्रितयोर्वचनं जल्पः जल्पविपर्ययो वितण्डा। यथा एकस्य पक्षः पुनर्भवोऽस्तीति न अस्तीति अपरस्य तौ च स्वस्वपक्षहेतुर्भिः स्वस्वपक्षं स्थापयतः परपक्षम् उद्धावयतः एष जल्पः जल्पविपर्ययो वितण्डा। वितण्डानां परपक्षे दोषवचनमात्रमेव। द्रव्यगुणकर्म सामान्य विशेष समवायः स्वलक्षणैः श्लोकस्थाने पूर्वमुक्तः। अथ प्रतिज्ञा प्रतिज्ञानां साध्यवचनं यथा नित्यः पुरुष इति। अथ स्थापना स्थापना नाम तस्या एव प्रतिज्ञाया हेतु दृष्टान्त उपनय निगमनैः स्थापना। पूर्वं हि प्रतिज्ञा पश्चात् स्थापना। किं हि अप्रतिज्ञातं स्थापयिष्यति तथा नित्यः पुरुषः इति प्रतिज्ञा हेतु अकृतकत्वाद् इति दृष्टान्तः। यथा आकारशम् इति उपनयः यथा च अकृतम् आकाशं तद्वच्च नित्यं तथा पुरुष इति निगमनं तस्मात् नित्य इति। अथ प्रतिष्ठापना प्रतिष्ठापना नाम या तस्या एव परप्रतिज्ञाया विपरीतार्थस्थापना। यथा अनित्यः पुरुषः इति प्रतिज्ञा हेतु ऐन्द्रिकत्वात् इति दृष्टान्तः। यथा घट इति उपनयो यथा घट ऐन्द्रियाका स च अनित्यः तथा च अयमिति निगमनं तस्मात् अनित्य इति। अथ हेतुः हेतूर्नाम उपलब्धिकारणं तत्प्रत्यक्षम् अनुमानम् ऐतिह्यम् औपम्यम् इति एभिर्हेतुभिः उपलभ्यते तत्तत्त्वम्। अथ दृष्टान्तः दृष्टान्तो नाम यत्र मूर्ख विदुषां बुद्धिसाम्यं यो वर्ण्यं वर्णयति यथा अग्निरुष्णः द्रवम् उदकं स्थिरा पृथिवी आदित्या प्रकाशक इति। यथा आदित्यः प्रकाशकस्तथा सांख्यज्ञानं प्रकाशकम् इति। उपनयो निगमनं च उक्तं। स्थापना प्रतिष्ठापना व्याख्यायाम् अथोत्तरम् उत्तरं नाम सार्धोपदिष्टे हेतौ वैधर्म्यवचनं वैधर्म्योपदिष्टे वा हेतौ साधर्म्यवचनं। यथा हेतुधर्मणो हेतुस्सधर्माणो विकारः शीतकस्य हि व्याधिर्हेतुभिः साधर्म्यं हिमशिशिर वातसंस्पर्शः इति ब्रुवतः परो ब्रूयात्। हेतुधर्माणो विकारः यथा शरीर अवयवानां दाह औष्ण्यकोथ प्रपचने हेतुर्वैधर्म्यं हिमशिशिर वातसंस्पर्शः इति। एतत् सविपर्ययम् उत्तरम्। अथ सिद्धान्तः सिद्धान्तो नाम स ह्यः परीक्षकैः बहुविधं परीक्ष्य हेतुभिश्च साधयित्वा स्थाप्यते निर्णयः स चतुर्विधः। सर्वतन्त्रसिद्धान्तः प्रतितन्त्रसिद्धान्तः अधिकरणसिद्धान्तः अभ्युपगमसिद्धान्तश्च इति। तत्र सर्वतन्त्रसिद्धान्तो नाम तस्मिन् सर्वास्मिन् तन्त्रे तत्तत् प्रसिद्धं। यथा सन्ति निदानानि सन्ति व्याधयः सन्ति सिद्ध्युपायाः साध्यानाम् इति। प्रतितन्त्रसिद्धान्तो नाम तस्मिन् एकैकस्मिन् तन्त्रे तत्तत् प्रसिद्धं। यथा अन्यत्र अष्टौ रसाः षडत्र पंचेन्द्रियाणि अत्र षडेन्द्रियाणि अन्यत्र तन्त्रे वाताधिकृताः सर्वे विकारा यथा अन्यत्र अत्र वाताधिकृता भूतकृताश्च प्रसिद्धाः। अधिकरण सिद्धान्तो नाम स यस्मिन् अधिकरणे प्रस्तूयमाने सिद्धानि अन्यानि अपि अधिकरणानि भवन्ति। यथा न मुक्तः कर्मानुबन्धिकं कुरुते निस्पृहत्वात् इति प्रस्तुते सिद्धाः कर्मफलमोक्षपुरुषप्रेत्यभावा भवन्ति। अभ्युपगम सिद्धान्तो नाम स यम् अर्थं सिद्धम परीक्षितम् अनुपदिष्टम् अहेतुकं वा वादकाले अभ्युपगमितुम् इच्छन्ति भिषजः तद् यथा द्रव्यं प्रधानम् इति कृत्वा वक्ष्यामः गुणः प्रधानम् इति कृत्वा वक्ष्यामः वीर्यं प्रधानम् इति कृत्वा वक्ष्यामः इति एवम् आदिः इति चतुर्विधः सिद्धान्तः। अथ शब्दः शब्दो नाम वर्णसमाम्नायः स च चतुर्विधः दृष्टार्थश्च अदृष्टार्थश्च सत्यश्च अनृतश्च इति। तत्र दृष्टार्थो नाम त्रिभिर्हेतुभिः दोषाः प्रकुप्यन्ति षड्भिरुपक्रमैश्च प्रशाम्यन्ति सति श्रोत्रादि सद्भावे शब्दादि ग्रहणमिति। अदृष्टार्थः पुनः अस्ति प्रत्यभावः अस्ति मोक्ष इति। सत्यो नाम यथार्थभूतः सन्त्यायुर्वेदोपदेशः सन्ति सिद्ध्युपायाः साध्यानां व्याधीनां सन्त्यारम्भफलानि इति सत्यविपर्याश्चानृतः। अथ प्रत्यक्षं नाम तद्यद् आत्मना च इन्द्रियश्च स्वयम् उपलभ्यते तत्र आत्मप्रत्यक्षः सुखदुःख इच्छा द्वेषादयः शब्दादयस्तु इन्द्रियप्रत्यक्षः। अथ अनुमानं नाम तर्को युक्त्यपेक्षः यथा अग्निं जरणशक्त्या बलं व्यायामशक्त्या श्रोत्रादीनि शब्दादि ग्रहणेन इति एवम् आदि। अथ ऐतिह्यं नाम आपतोपदेशो वेदादिः। अथ औपम्यं नाम यद् अन्येन अन्यस्य सादृश्यम् अधिकृत्य प्रकाशनं यथा दण्डेन दण्डकस्य धनुषा धनुस्तम्भस्य इक्ष्वासेन आरोग्यदस्य इति।
अथ संशयः संशयो नाम संदेहलक्षणानुसन्दिग्ध एषु अर्थेषु अनिश्चयः यथा दृष्टा हि अयम् उपेताश्च अनुपेताश्च तथा सक्रियाश्च क्रियाश्च पुरुषः शीघ्र भङ्गाश्चिराजीविनश्च एतद् उभयदृष्टत्वात् संशयः किमस्ति खलु कालमृत्युर्तत् नास्ति इति। अथ प्रयोजनं नाम यद् अर्थम् आरभ्यन्त आरम्भः यथा यद्य काल मृत्युरस्ति ततो अहम् आत्मानम् आयुष्यैरुपचर्य अप्ययमाणाय आयुष्याणि च हरिष्यामि कथं माम अकाल मृत्युः प्रसहते इति। अथ सव्यभिचारं नाम यद् व्यभिचरणं यथा भवेत् इदम् औषधम् अस्मिन् व्याधौ यौगिकम् अथवा न इति। अथ जिज्ञासा नाम परीक्षा यथा भेषज परीक्षोत्तरकालम् उपदेक्ष्यते। अथ व्यवसायो नाम निश्चयः यथा वातिक एव अयं व्याधिः इदम् एवास्य भेषजं च इति। अर्थप्राप्तिर्नाम यत्रैकन अनर्थेन उक्तेन अपरस्य अर्थस्य अनुक्तस्यपि सिद्धिः यथा न अयं सन्तर्पणसाध्यो व्याधिरिति उक्ते भवत्यर्थप्राप्तिः अपतर्पणसाध्यो अयम् इति न अनेन दिवा भोक्तव्यमिति उक्ते भवत्य अर्थप्राप्तिः निशि भोक्तव्यमिति। अथ संभवः यो यथा संभवति स तस्य संभवः यथा षड्धातवो गर्भस्य व्याधेर अहितं हितम् आरोग्यस्य इति। अथ अनुयोज्यं नाम यद्वाक्यं वाक्यदोषयुक्तं तत् सामान्यतो व्याकृतेषु अर्थेषु वा विशेषग्रहणार्थं यद्वाक्यं तदपि अनुयोज्यं यथा संशोधनसाध्यो अयं व्याधिः इति उक्ते किं वमनसाध्यो अयं किं वा विरेचनसाध्यः इति अनुयुज्यते। अथ अननुयोज्यं नाम तो विपर्ययेण यथा अयम् असाध्यः। अथ अनुयोगो नाम स तद्विद्यानां तद्विद्येरेव सार्धं तंत्रैकदेशे वा प्रश्नः प्रश्नैकदेशो वा ज्ञानविज्ञानवचन प्रतिवचन परीक्षा अर्थमादिश्यते यथा नित्यः पुरुषः इति प्रतिज्ञाते यत् परः को हेतु इति आह स्वानुयोगः। अथ प्रत्यनुयोगो नाम अनुयोगस्य यथा अस्यानुयोगस्य पुनः को हेतुरिति। अथ वाक्यदोषो नाम यथा खलु अस्मिन् अर्थे न्यूनम् अधिकम् अनर्थम् अपार्थकं विरुद्धं च इति एतानि हि अन्तरेण न प्रकृतो अर्थः प्रणश्येत। तत्र न्यूनं प्रतिज्ञा हेतु उदाहरण उपनय निगमनं नानाम् अन्यतमेनापि न्यूनं भवति यद्वा बहुपदिष्ट हेतुकेन हेतुना साध्यते यत्तच्च न्यूनम्। अथ अधिकं नाम यज्ञ अणविपरीतं यद्वायुर्वेदे भाष्यमाणे बार्हस्पत्यम् औषणं समन्यद्वा यत्किंचिद् प्रतिसंबद्धार्थम् उच्यते यद्वा संबद्धार्थम् अपि द्विरभिधीयते एतत् पुनरुक्तदोषत्वादधिकं तच्च पुनरुक्तं द्विविधम् अर्थपुनरुक्तं शब्दपुनरुक्तं च तत्र अर्थपुनरुक्तं यथा भेषजम् औषधं साधनम् इति शब्दपुनरुक्तं पुनर्भेषजं भेषजम् इति। अनर्थकं नाम यद्वचनम् अक्षरग्राममात्रम् एव स्यात् पंचवर्गवर्णं चार्थतो गृह्यते। अथ अपार्थकं नाम यद् अर्थवच्च परस्परेण असंसज्जीयमानम् अर्थकं यथा चक्रवंश व्रज निशाकरा इति। अथ विरुद्धं नाम यद् दृष्टान्त सिद्धान्त समयै विरुद्धं तत्र पूर्वं दृष्टान्त सिद्धान्तावोक्तको समयः पुनस्त्रिधा भवति यथा आयुर्वेदिक समयः याज्ञिक समयः मोक्षशास्त्रिक समयश्च इति। तत्र आयुर्वेदिक समयः चतुष्पादं भेषजम् इति याज्ञिक समयः आलभ्य यज्यमानैः पशव इति मोक्षशास्त्रिक समयः सर्वभूतेषु अहिंसेति। तत्र स्वसमय विपरीतम् उच्यमानं विरुद्धं भवति इति वाक्यदोषः। अथ वाक्यप्रशंसा नाम यथा खलु अस्मिन् अर्थे त्वन्यूनम् अनधिकम् अर्थवत् अनपार्थकम् अविरुद्धम् अधिगतपदार्थं च इति यत्तद्वाक्यम् अननुयोज्यम् इति प्रशस्यते। अथ छलं नाम परिशठम् अर्थभासम् अनर्थकं वाग्वस्तुमात्रम् एव तद्विविधं वाक्छलं सामान्यछलं च। तत्र वाक्छलं नाम यथा कश्चित् ब्रूयात् नवतंत्रो अयं विषगिति अथ विषग् ब्रूयात् न अहं नवतंत्र एकतंत्रोऽहम् इति परो ब्रूयात् न अहं ब्रवीमि नवतंत्राणि तव इति अपितु नवाभ्यस्तं ते तंत्रमिति भिषग् ब्रूयात् न मया नवाभ्यस्तं तंत्रम् अनेकधाभ्यस्तं मया तंत्रमिति।
एतत् वाक्छलं सामान्यछलं नाम यथा व्याधिप्रशमनाय औषधिभिः इति युक्ते परो ब्रूयात् सत् प्रशमनोय इति। किं नु भवान् आह सन् हि रोगाः सदौषधं यदि च सत्प्रशमनाय भवति तत्र सत्कासः सत्क्षयः सत्सामान्यात् कासस्थे क्षयप्रशमनाय भविष्यति इति एतत् सामान्यच्छलम्। अथ अहेतुः अहेतुर्नाम प्रकरण समाः संशय समाः वर्ण्य समश्चरेति। तत्र प्रकरण समो नाम हेतुर्यथा अन्यः शरीरादात्मा नित्य इति परो ब्रूयात् यस्मात् अन्यः शरीरात् आत्मा तस्मात् अनित्यः शरीरं हि अनित्यम् अतो विधर्मिणा च आत्मना भवितव्यम् इति एष च अहेतुः न हि य एव पक्षः स एव हेतुरिति। संशय समो नाम अहेतुर्य एव संशय हेतुः स एव संशयच्छद हेतुः। यथा अयम् आयुर्वेद एकदेशम् आह किन्वयं चिकित्सकः स्यात् न वेति संशये परो ब्रूयात् यस्माद् अयम् आयुर्वेद एकदेशम् आह तस्मात् चिकित्सको अयमिति न च संशयच्छेद हेतुं विशेषयति एष च अहेतुः न हि य एव संशय हेतुः स एव संशयच्छेद हेतुर्भवति। वर्ण्यसमो नाम हेतुः नाम अहेतुः यो हेतुर्वर्ण्यविशिष्टाः यथा कश्चिद् ब्रूयात् अस्पर्शत्वात् बुद्धिरनित्या शब्दावदित इति। अत्र वर्ण्यः शब्दो बुद्धिरपि वर्ण्या तद् उभयवर्ण्यविशिष्टत्वात् वर्ण्यसमो अपि अहेतुः। अतीतकालं नाम यत् पूर्वं वाच्यं तत् पश्चात् उच्यते तत् कालातीतत्वात् अग्राह्यं भवति इति। पूर्वं वा निग्रह प्राप्तम् अनिगृह्य परिगृह्य पक्षान्तरितं पश्चात् निगृह्यते तत्तस्यातीतकालत्वात् निग्रहवचनम् असमर्थं भवति इति। उपालम्बो नाम हेतोर्दोषवचनं यथा पूर्वम् अहेतवो हेतवाओ भाषा व्याख्याताः। अथ परिहारो नाम तस्य एव दोषवचनस्य परिहरणं यथा नित्यम् आत्मानि शरीरस्ते जीवलिङ्गान्य उपलभ्यन्ते तस्य च आगमनान्नोपलभ्यन्ते तस्मादन्यः शरीराद् आत्मा नित्यश्च इति। अथ प्रतिज्ञाहानिर्नाम स पूर्वपरिगृहीतां प्रतिज्ञां पर्यनुयुक्तो यत् परित्यज्यति यथा प्राक् प्रतिज्ञां कृत्वा नित्यः पुरुषः इति पर्यनुयुक्तस्त्वाह अनित्य इति। अथ अभ्यनुज्ञा नाम साया इष्टानिष्टा अभ्योपगमः। अथ हेत्वन्तरं नाम प्रकृत हेतौ वाच्ये यद् विकृत हेतुम् आह। अथ अर्थान्तरं नाम एकैकस्मिन्नपि वक्तव्ये अपरं यद् आह यथा ज्वरलक्षणे वाच्ये प्रमेह लक्षणम् आह। अथ निग्रहस्थानं नाम पराजय प्राप्तिः तच्च त्रिरभिहितस्य वाक्यस्य अपरिज्ञानं परिषदि विज्ञानवत्यां यद्वा अननुयोज्यस्य अनुयोज्यस्य च अननुयोगः। प्रतिज्ञाहानिः अभ्यनुज्ञा कालातीतवचनम् अहेतुः न्यूनम् अधिकं व्यर्थम् अनर्थकं पुनरुक्तं विरुद्धं हेत्वन्तरम् अर्थान्तरं च निग्रहस्थानम् इति वादमार्गपदानि यथोद्देशम् अभिनिर्दिष्टानि भवन्ति। वादस्तु खलु विषयां प्रवर्तमानो प्रवर्तेत आयुर्वेद एव नान्यत्र। अत्र हि वाक्यप्रतिवाक्य विस्तराः केवलश्च उपपत्तयः सर्वाधिकरण्येषु ताः सर्वाः समेवेक्षावेक्ष्य सर्वं वाक्यं ब्रूयात् न प्रकृतकर्मशास्त्रम् अपरीक्षितम् असाधकम् अकुलम् अव्यापकं वा सर्वं च हेतुम् अब्रूयात्। हेतुमन्तो हि अकलुषाः सर्व एव वादविग्रहश्चिकित्सिते कारणभूताः प्रशस्त बुद्धि वर्धकत्वात् सर्वारम्भसिद्धिं हि अव्यहत उपहता बुद्धिः। इमानि खलु तावदिह कानिचित् प्रकरणानि भिषजां ज्ञानार्थमुपदिक्षामः ज्ञानपूर्वकं हि कर्मणां समारम्भं प्रशंसन्ति कुशला ज्ञात्वा हि कारणकरणकार्ययोनि कार्यकार्यफल अनुबन्ध देशकाल प्रवृत्ति उपायान् सम्यक् अभिनिवर्तमानाः कार्य अभिनिर्वृत्ति इष्टफलानुबन्धं कार्यम् निर्वर्तयन्ति अतिमहता यत्नेन कर्ता। तत्र कारणं नाम तद् यत् करोति स एव हेतु स कर्ता। करणं पुनस्तद् यद् उपकरणाय उपकल्पते कर्तुं कार्याभिनिर्वृत्तो प्रयतमानस्य। कार्ययोनिस्तु सा या विक्रियमाणा कार्यत्वम् आप्याद्यते कार्यं तु तद्यस्य अभिनिर्वृत्तिम् अभिसन्धाय कर्ता प्रवर्तते। कार्यफलं पुनस्तद् यत् प्रयोजना कार्याभिनिर्वृत्तिरिष्यते अनुबन्धः खलु स ह्यः कर्तारम् अवश्यम् अनुबध्नाति कार्याद् उत्तरकरं कार्यनिमित्तः शुभो वापि अशुभो भावः। देशस्तु अधिष्ठानं कालः पुनः परिणामः प्रवृत्तिस्तु खलु चेष्टा कार्यार्थः स एव क्रियाकर्म यत्नः कार्यसमारम्भश्च। उपायः पुनस्त्रयाणां कारणादीनां सौष्ठवम् अभिविधानं च सम्यक् कार्याकार्य
फलानुबन्धवर्जानां कार्याणाम् अभिनिर्वर्तयक इत्यस्तुपायः कृतेन उपायार्थो अस्ति न च विद्यते तदात्वे कृताच्चोत्तरकालं फलं फलच्चनुबन्ध इति। एतद्दशविधम् अग्रे परीक्षं ततो अनन्तरं कार्यार्था प्रवृत्तिरिष्टा तस्मात् भिषक्कार्यं चिकीर्षुः प्राक् कार्यसमारम्भात् परीक्षा केवलं परीक्षकर्मसमारम्भेत कर्तुं तत्र च इतभिषकभिषग्वा विषजं कश्चित् एवं खलु पृच्छेत् वमन विरेचन अस्थापन अनुवासन शिरो विरेचनानि प्रयोक्तु कामेन विषजा कतिविधया परीक्षया कतिविधमेव परीक्षं कश्चात्र परीक्ष विशेषः कथं च परीक्षवितव्यः किं प्रयोजना च परीक्षा क च वमनादीनां प्रवृत्तिः क च निवृत्तिः प्रवृत्ति निवृत्ति लक्षण संयोगे च किं नैष्टिकं कानि च वमनादीनां भैषज द्रव्याणोपयोगं गच्छन्ति इति। स एवं पृष्टो यदि मोहयितुम् इच्छेत् ब्रूयाद् एनं बहुविधा हि परीक्षा तथा परीक्षं विधिं भेदः कथमेन विधिभेद प्रकृत्यन्तरेण भिन्नया परीक्षया केन वा विधिभेद प्रकृत्यन्तरेण परीक्षस्य भिन्नस्य भेदाग्रं भवान् पृच्छत्य व्याख्यामानं नेदानीं भवतो अन्येन विधिभेद प्रकृत्यन्तरेण भिन्नया परीक्षा अन्येन वा विधिभेद प्रकृत्यन्तरेण परीक्षस्य भिन्नस्य अभिलषितम् अर्थं श्रोतृमन्येन परीक्षा विधिभेदेन अन्येन वा विधिभेद प्रकृत्यन्तरेण परीक्षं भित्त्वान्यथा चक्षाण इच्छां पूरये अयम् इति। स यद् उत्तरं ब्रूयामत्तत् समीक्ष्य उत्तरं वाच्यं स्याद् यथोक्तं च प्रतिवचन विधिम् अपेक्ष्य सम्यक् यदि तु ब्रूयाञ्चैनं मोहयितुम् इच्छेत् प्राप्तं तु वचनकालं मन्येत् कामम् अस्मै ब्रूयाद् आप्तमेव निखिलेन द्विविधा तु खलु परीक्षा ज्ञानवतां प्रत्यक्षम् अनुमानञ्च एतद्धि द्वयम् उपदेशश्च परीक्षा स्यात् एवम् एषा द्विविधा परीक्षा त्रिविधा वा सह उपदेशेन। दशविधं तु परीक्षं कारणादिति यद् उक्तम् अग्रे तदिह भिषगादिषु संसार्य संदर्शयिष्यामः। इह कार्यप्राप्तौ कारणं भिषक् करणं पुनर्भेषजं कार्ययोनि धातुर्वैषम्यं कार्यं धातुसाम्यं कार्यफलं सुखावाप्तिः अनुबन्धः खलु आयुः देशो भूमिरातुरश्च कालः पुनः संवत्सरश्च आतुरावस्था च प्रवृत्तिः प्रतिकर्मसमारम्भः उपायस्तु भिषगादीनां सौष्ठवम् अभिविधानं च सम्यक्। इह अपि अस्य उपायस्य विषयः पूर्वेण एव उपाय विशेषणेन व्याख्यातः इति। कारणादीनि दशसु भिषगादिषु संसार्य संदर्शितानि तथैव अणुपूर्वेर एतद्दशविधं परीक्षम् उक्तं च तस्य यो यो विशेषो यथा यथा च परीक्षितव्यः स तथा तथा व्याख्यास्यते। कारणं भिषगिति उक्तम् अग्रे तस्य परीक्षा भिषक्लां यो भिषज्यति यः सूत्रार्थ प्रयोग कुशलः यस्य चायुः सर्वथा विदितं यथावत् स च सर्वधातु साम्यं चिकीर्षन्ना आत्मनाम् एव आदितः परीक्षेत गुणेषु गुणतः कार्याभिनिर्वृत्तिं पश्यन् क्वचिद् अहम् अस्य कार्यस्य अभिनिर्वर्तने समर्थो न वेति तत्रैव भिषग्गुणा यैरुपपन्नो भिषग्धातु साम्याम् अभिनिर्वर्तने समर्थो भवति तद्यथा पर्यवदात् श्रुतता परिदृष्टकर्मता दाक्ष्यं शौचं जितहस्तता उपकरणवत्ता सर्वेन्द्रियोपपन्नता प्रकृतिज्ञता प्रतिपत्तिज्ञता च इति। करणं पुनर्भेषजं भेषजं नाम यद् तद्य उपकरणाय उपकल्पते भेषजो धातु साम्याभिनिर्वृत्तौ प्रयतमानस्य विशेषतश्च उपबायेन तेभ्यः तद्विविधं व्यपाश्रयं भेदात् दैव व्यपाश्रयं युक्ति व्यपाश्रयं चैति। तत्र दैव व्यपाश्रयं मंत्र औषधि मणि मंगल बलि उपहार होम नियम प्रायश्चित उपवास स्वस्थेयन प्रणिपाताद्गमनादि युक्ति व्यपाश्रयं संशोधन उपशमने चेष्टाश्च दुष्टफलाः एतच्च एव भेषजम् अंगभेदादपि द्विविधं द्रव्यभूतम् अद्रव्यभूतं च। तत्र यद्द्रव्यभूतं तत् उपायाभि उपलुतम् उपायो नाम भयदर्शन विस्मापन विस्मारण क्षोभन हर्षण भर्त्सन वधन बंध स्वप्न संवाहनादिर्भूतो संवादिर अमूर्तो भावविशेषो यथोक्ताः सिद्धि उपायाश्च उपाय अभिप्लुता इति। यत्तु द्रव्यभूतं तद्वमनादिषु योगम उपेति तस्याप्यं परीक्षा इदम एवं प्रकृति एवं गुणम एवं प्रभावम अस्मिन् देशे जातम अस्मिन् ऋतौ एवं गृहीतम एवं निहितम एवं उपस्कृतमनया च मात्रया युक्तम अस्मिन् व्याधौ एवं विधस्य पुरुषस्य एव अतावन्तं दोष
अपकर्षयति उपशमयति वा यद् अन्यदपि च एवं विधं भेषजं भवेच्च अनेन विशेषेण युक्तमिति। कार्ययोनिर्धातु वैषम्यं तस्य लक्षणं विकारागमः। परीक्षा तु अस्य विकार प्रकृतेश्च एव उणातिरिक्तलिङ्ग विशेषावेक्षणं विकारस्य च साध्यासाध्य मृदुदारुण लिंग विशेषावेक्षणम् इति। कार्यं धातुसाम्यं तस्य लक्षणं विकारोपशमः। परीक्षा तु अस्य ऋक् उपशमनं स्वरवर्णयोगाः शरीरोपचयाः बलवृद्धिः अव्यवहार्याभिलाषाः रुचिर आहारकाले अव्यवृतस्य च आहारस्य काले सम्यक् जरणं निद्रा लाभो यथा कालं वैकारिणां च स्वप्नानाम् अदर्शनं सुखेन च प्रतिबोधं वातमूत्र पूषरेतसां मुक्तिः सर्वकारैर्मनोबुद्धि इन्द्रियाणां च अव्यापत्तिरिति। कार्यफलं सुखावाप्तिः तस्य लक्षणं मनोबुद्धि इन्द्रिय शरीरतुष्टिः। अनुबन्धस्तु खलु आयुः तस्य लक्षणं प्राणैः सह संयोगः। देशस्तु भूमिरातुरश्च तत्र भूमिपरीक्षा आतुरपरिज्ञानहेतोर्वा स्याद् औषधपरिज्ञानहेतोर्वा तत्र तावद् इयम् आतुरपरिज्ञानहेतोः तद्यथा अयं कस्मिन् भूमिदेशे जातः सवृद्धो व्याधितो वा तस्मिन्नश्च भूमिदेशे मनुष्याणाम् इदम् आहारजातम् इदं विहारजातम् इदम् आचारजातम् एतावच्च बलम् एवं विधं सत्वम् एवं विधं सात्म्यम् एवं विधो दोषाः भक्तिर् इयम् इमे व्याधया हितम् इदम् अहितम् इदम् इति प्रायोग्रहणेन। औषध परिज्ञान हेतोस्तु कल्पेषु भूमि परीक्षा वक्ष्यते। आतुरस्तु खलु कार्यदेशः तस्य परीक्षा आयुषः प्रमाण ज्ञान हेतुर्वा स्यात् बलदोष प्रमाण ज्ञान हेतुर्वा तत्र तावद् इयं बलदोष प्रमाण ज्ञान हेतोः दोष प्रमाण अनुरूपो हि भेषज प्रमाण विकल्पो बल प्रमाण विशेषेण उपेक्षो भवति। सहसा हि अतिबल औषधम् अपरीक्षक प्रयुक्तम् अल्पबलम् आतुरम् अतिपातयेत् न हि अतिबलान् अग्नेय वायव्यम् अन्यानि औषधानि अग्निक्षारशस्त्रकर्माणि वा शक्यन्ते अल्पबलैः सोढ्ढुम् असह्यात्यतितीक्ष्ण वेगत्वाद्धितानि सद्य प्राणहराणि स्युः। एतच्च एव कारणमपेक्षमाणा हीनबलम् आतारं विषादकरैर् मृदुसुकुमार प्रायैः उत्तरोत्तर गुरुभिर्विभ्रमैः अनात्यैकश्च उपचरणत्यो औषधैः विशेषतश्च नारी ताहि अनवस्थित मृदु विवृत विक्लवद् हृदयाः प्रायः सुकुमार्या बलः परसंस्तभ्याश्र तथा बलवती बलवद्व्याधि परिगते स्वल्प बलम् औषधम् अपरीक्षक प्रयुक्तम् असाधकम् एव भवति। तस्माद् आतुरं परीक्षेत प्रकृतश्च विकृतितश्च सारतश्च संहननतश्च प्रमाणतश्च सात्म्यतश्च सत्वतश्च आहार शक्तितश्च व्यायाम शक्तितश्च वयश्च इति बल प्रमाण विशेष ग्रहण हेतुः। तत्र प्रकृत्यादीन भावान् अनुव्याख्यास्यामः तद्यथा शुक्रशोणित प्रकृतिं कालगर्भाशय प्रकृतिं आतुर आहार विहार प्रकृतिं महाभूत विकार प्रकृतिं च गर्भशरीरम् आपेक्षते। एतानि हि येन दोषेण अधिकेन एकेन अनेकेन वा सम अनुबध्यन्ते तेन तेन दोषेण गर्भो अनुबध्यते ततः सा दोष प्रकृतिर उच्यते मनुष्याणां गर्भादि प्रवृत्ता। तस्मात् श्लेष्मणः प्रकृतया केचित् पित्तलाः केचित् वातलाः केचित् संसृष्टाः केचित् समधातवः केचित् भवन्ति तेषां हि लक्षणानि व्याख्यास्यामः। श्लेष्मा हि स्निग्धश्लक्ष्ण मृदु मधुर सार सांद्र मंद स्तिमित गुरुशीत विज्जलाच्चाः तस्य स्नेहात् श्लेष्मलाः स्निग्धांगाः श्लक्ष्णत्वात् श्लक्ष्णांगाः मृदुत्वात् दृष्टि सुख सुकुमार अवदात गात्राः माधुर्यात् प्रभूत शुक्र व्यवाय आपत्याः सारत्वात् सार संवत् स्थिर शरीराः सांद्रत्वात् उपचित परिपूर्ण सर्वांगाः मंदत्वात् मंद चेष्टा आहार व्याहाराः स्थैमित्यात् अशीघ्र समारंभ क्षोभ विकाराः गुरुत्वात् साराधिष्ठित अवस्थित गतयः शैत्यात् अल्पक्षुत तृष्णा संताप स्वेद दोषाः विज्जलत्वात् सुशिष्ट सार सन्निबंधनाः तथा अच्छत्वात् प्रसन्न दर्शन आननाः प्रसन्न स्निग्ध वर्ण स्वराश्च भवन्ति। त एवं गुणयोगाश्च श्लेष्मला बलवन्तो वसुमन्तो विद्यावन्त ओजस्विनः शान्ता आयुष्मन्तश्च भवन्ति। पित्तम् उष्णं तीक्ष्णं द्रवं विस्रम अम्लं कटुकञ्च तस्य उष्णात् पित्तना भवन्ति उष्ण असहा उष्णमुखा सुकुमार अवदात गात्राः प्रभूत विप्लुव्यंग तिलपीडकाः शुत्पिपासावन्ताः क्षिप्रबली पलित खालित्य दोषाः प्रायो मृदु अल्प कपिल श्मश्रु लोम केशाश्च तैक्ष्णात् तीक्ष्ण पराक्रमः तीक्ष्ण आग्नेयः प्रभूताशनपाणाः क्लेश असहिष्णवो दन्दशुकाः दर्वत्वात् शिथिल मृदु संधि मांसाः प्रभूत सृष्ट स्वेद मूत्र पुरुषाश्च विस्रत्वात् प्रभूत पूतिकक्षास्य शिरः शरीरगन्धाः कटु अम्लत्वात् अल्प शुक्र व्यवाय आपत्याः तम एवं गुणयोगात् पित्तला मध्य बला मध्यायुषो मध्य ज्ञान विज्ञान वित्त उपकरणवन्तश्च भवन्ति। वातस्तु
वृक्ष लघु चल बहु शीघ्र शीत परुष विशदः तस्य रोक्षाद वातला वृक्ष अपचित अल्प शरीरः प्रतत वृक्ष श्याम सन्निसक्त जर्जर स्वराः जागरूकाश्च भवन्ति लघुत्वात् लघु चपल गति चेष्टा आहार विहाराः चलत्वात् अनवस्थित संधि अक्षी भ्रूणोष्ठ जिह्वा शिरा स्कंद पाणिपादाः बहुत्वात् बहु प्रलाप कंडना शिरा प्रतानाः शीघ्रत्वात् शीघ्र समारंभ क्षोभ विकाराः शीघ्र त्रास राग विरागाः श्रुतग्राहिणो अल्पी अल्पस्मृतश्च शैत्यात् शीत सहिष्णवः प्रतत शीतकोद्वेषक स्तंभाः पारुष्यात् परुष केश श्मश्रु रोम नख दशन वदन पाणिपादांगाः वैशद्यात् स्फुटित अंग अवयवः सतत संधि शब्द गामिन्यश्च भवन्ति तम एवं गुण योगाद वातलाः प्रायेण अल्प बलश्च अल्प आयुश्च अल्प आपत्यश्च अल्प साधनाश्च अल्प धनाश्च भवन्ति संसर्गात् संसृष्ट लक्षणाः सर्व गुण समुदितास्तु समधातवः इति एवं प्रकृतितः परीक्षेत विकृतितश्च इति विकृतिरुच्यते विकारः तत्र विकारं हेतु दोष दुष्य प्रकृति देश काल बल विशेषेर विकृतिश्च परीक्षेत न हि अनंतरेण हेत्वादीनां बल विशेषं व्याधि बल विशेष उपलब्धिः यस्य हि व्याधिर दोष दुष्य प्रकृति देश काल बल साम्यं भवति महच्च हेतु लिंग बलं स व्याधिर बलवान भवति तद् विपर्याच्च अल्प बलः मध्य बलस्तु दोष दुष्यादीनां अन्यतम असामान्यात् हेतुलिंगम मध्यबलत्वाच्च उपलभ्यते सारतश्चेति साराणि अष्टौ पुरुषाणां बलमान विशेष ज्ञानार्थम उपदिश्यन्ते तद यथा त्वग्रक्त मांसमेदो अस्ति मज्ज शुक्र सत्वानि इति तत्र स्निग्ध श्लक्ष्ण मृदु प्रसन्न सूक्ष्म अल्प गंभीर सुकुमार लोमा सप्रवेश त्वक साराणां सा सारता सुख सौभाग्य ऐश्वर्य उपभोग बुद्धि विद्या आरोग्य प्रहर्षणान्य आयुष्यत्वं चाचष्टे कर्णाक्षिमुख जिह्वा नासाउष्ट पाणिपादतल नख ललाट मेहनम स्निग्ध रक्तवर्णम श्रीमद् भ्राजिष्णु रक्तसाराणां सा सारता सुखम उद्वता मेधा मनस्वित्वं सोकुमार्यम अनतिबलम क्लेश असहिष्णुत्वम उष्ण असहिष्णुत्वं चाचष्टे शंख ललाट कर्काटिका अक्षिगंध हनुग्रीवा स्कंद उदर कक्ष वक्षाः पाणिपाद संदयः स्थिर गुरु शुभ मांस उपचित मांस साराणां सा सारता क्षमां धृतिम अलोल्यम वित्तम विद्यां सुखम आर्जवम आरोग्यम बलम आयुष्य दीर्घमाचष्टे वर्ण स्वर नेत्र केश लोम नखदंत ओष्टमूत्र पुरुषेषु विशेषतः स्नेह मेध साराणां सा सारता वित्त ऐश्वर्य सुख उपभोग प्रदानानि आर्जवम सुकुमार उपचारतां चाचष्टे पार्ष्णि गुल्फ जानु अरत्नि जत्रु चिबुक शिरः परव स्थूलाः स्थूलास्ति नखदंताश्च अस्ति साराः ते महोत्साहाः क्रियावन्ताः क्लेशसाः स्थार स्थिर शरीरा भवन्ति आयुष्मन्तश्च मृद्वंगाः बलवन्ताः स्निग्धवर्णस्वराः स्थूल दीर्घवृत्त संदेश्च मज्जसाराः ते दीर्घायुषो बलवन्ताः श्रुतवित्त विज्ञान अपत्य सम्मान भाजश्च भवन्ति सौम्यः सौम्य प्रेक्षणः क्षीरपूर्ण लोचना इव प्रहर्ष बहुलः स्निग्धवृत्त सार सम संहत शिखर दशनः प्रसन्न स्निग्धवर्ण स्वरा भ्राजिष्णवो महास्फीकश्च शुक्रसाराः ते स्त्रीप्रिय उपभोगो बलवन्ताः सुख ऐश्वर्य आरोग्य वित्त सम्मान अपत्य भाजश्च भवन्ति स्मृतिमंतो भक्तिमन्तः कृतज्ञः प्राज्ञः शुचयो महोत्साह दक्षा धीराः समर विक्रांत योधिनस्त्यक्त विषादाः सुव्यवस्थित गति गंभीर बुद्धि चेष्टा कल्याणाभिनिवेशिनश्च सत्वसाराः तेषां स्वलक्षणैरेव गुणा व्याख्याताः तत्र सर्वैः सारैः उपपेताः पुरुषाः भवन्ति अतिबलाः परम सुखयुक्ताः क्लेशसहाः सर्वारंभेषु आत्मनि जातप्रत्ययाः कल्याणाभिनिवेशिनः स्थिर समाहित शरीरः सुसमाहित गतयः स अनुनाद स्निग्ध गंभीर महास्वरः सुख ऐश्वर्य वित्त उपभोग सम्मान भाजो मंद जरसो मंद विकाराः प्राय तुल्यः गुण विस्तीर्ण अपत्याश्चिरजीविनश्च अतो विपरीतस्तु असाराः मध्यानां मध्ये हि सार विशेष गुण विशेष व्याख्याता भवन्ति इति साराणि अष्टौ पुरुषाणां बल प्रमाण विशेष ज्ञानार्थम उपदिष्टानि भवन्ति कथं तु शरीरमात्र दर्शनाद् एव भिषक्मुयेत् अयम् उपचितत्वात् बलवान् अयम् अल्पबलः कृशत्वात् महाबलो अयम् महाशरीरत्वात् अयम् अल्पशरीरत्वात् अल्पबला इति दृश्यन्ते हि अल्पशरीरा कृशाश्चैके बलवन्तः तत्र पिपीलिका भारहरणवत् सिद्धिः अतश्च सारतः परीक्षेत् इति उक्तम् संहननश्चैति संहननं संहतिः संयोजनम् इति एको अर्थः तत्र समसु विभक्तास्ति सुबद्ध संधि सुनिविष्ट मांस शोणितं सुसंहतं शरीरमिति उच्यते तत्र सुसंहत शरीरः पुरुषः बलवन्तः विपर्येण अल्पबलाः मध्यत्वात् संहननस्य मध्यबला भवन्ति प्रमाणतश्चैति शरीर प्रमाणम्
पुनर्यथा स्वेन अंगुली प्रमाणेन उपदेक्ष्यते उच्छेद विस्तारायां यथाक्रमम्। तत्र पादौ चत्वारि षट् चतुर्दश अंगुलानि, जङ्घे तु 18 अंगुले, 16 अंगुला परिक्षेपे च जानुनीर्चतुरंगुले, 16 अंगुल परिक्षेपे, 63 अंगुल परिक्षेपाव 18 अंगुला उरु, षड अंगुलिर्दीर्घौ वृषणाव 8 अंगुल परिणाहौ, शेफाः षड अंगुली दीर्घं, 5 अंगुल परिणाहं, 12 अंगुली परिणाहो भगाः, 16 अंगुली विस्तारा कटी, 10 अंगुलं बस्ति शिरः, 10 अंगुली विस्तारं, 12 अंगुलम् उदरं, 10 अंगुलं विस्तीर्णे, 12 अंगुलायां पार्श्वे, 12 अंगुलं स्तनान्तरं, 2 अंगुलं स्तनपर्यन्तं, 24 अंगुल विशालं, 12 अंगुल उच्छेदम् उरः, 2 अंगुलं हृदयम्, 8 अंगुलौ स्कन्धौ, 6 अंगुलौ अंशौ, 16 अंगुलौ प्रबाहु, 15 अंगुलौ प्रपाणि, हस्तौ 12 अंगुलौ, कक्षावष्ट अंगुलौ त्रिकम्, 12 अंगुलौ तोत्सेदम्, 18 अंगुलोत्सेदं पृष्ठं, 4 अंगुल उच्छेदा, 22 अंगुल परिणाह शिरोधरा, 12 अंगुल उच्छेदं, 24 अंगुली परिणाह माननम्, 5 अंगुल मानस्यं, चिबुक ओष्ठ कर्णाक्षी मध्यासीतका ललाटं, 4 अंगुलं, 16 अंगुल उच्छेदं, 23 अंगुल परिणाहं शिरः इति पृथक् एवं पृथकत्वेन अंगावयवानां मानम् उक्तं। केवलं पुनः शरीरम् अंगलिपर्वाणि चतुरशीतिः तद् अयं विस्तार समं समुच्यते। तत्र आयुर्बलम् ओजः सुखम् ऐश्वर्यं वित्तम् इष्टश्च अपरे भावा भवन्ति ताः प्रमाणावति शरीरे विपर्यस्तु हीने अधिके वा। सात्म्यतश्चेति सात्म्यं न प्रतद्यात् सातत्येन उपसेव्यमाणम् उपसेवते। तत्र ये घृतक्षीर तैल मांसरस सात्म्याः सर्वरस सात्म्याश्च ते बलवन्ताः क्लेशसः चिरजीविनश्च भवन्ति। वृक्ष सात्म्याः पुनरेकरस सात्म्याश्च ये ते प्रायेण अल्पबला अल्पक्लेशसः अल्पायुषो अल्पसाधनाश्च भवन्ति। व्यामिश्र सात्म्यास्तु ये ते मध्यबलाः सात्म्यनिमित्तो भवन्ति। सत्वतश्चेति सत्वमुच्यते मनः तच्छरीरस्य तंत्रकम् आत्मसंयोगात् तत्त्रिविधं बलभेदेन प्रवरं मध्यमम् अवरञ्च इति। अतश्च प्रवरमध्य अवरसत्वाः पुरुषा भवन्ति। तत्र प्रवरसत्वाः सत्त्वसारांस्ते सारेषु उपदिष्टाः। स्वल्पशरीराः अपि ते निज आगन्तुनिमित्तासु महतीषु अपि पीडासु अव्यथा दृश्यन्ते सत्त्वगुणवैशेष्यात्। मध्यसत्त्वास्तु परान् आत्मनि उपनिधाय संस्तम्भयन्ति। आत्मना आत्मानं परैर्वापि संस्तम्भ्यन्ते। हीनसत्त्वास्तु न आत्मना नापि परैः सत्त्वबलं प्रतिशक्यन्ते उपस्तम्भयितुं। महाशरीरा हि अपि ते स्वल्पानामपि वेदनानाम् असहा दृश्यन्ते। सन्निहित भयशोकलोभमोहमाना रौद्र भैरवद्विष्ट बिभत्स विकृत संकथास्वपि च पशुपुरुषमांस शोणितानि चावेक्ष्य विषाद वैवर्ण्य मूर्छा उन्माद भ्रम प्रपतनानाम् अन्यतमाम् अनुबध्नते अथवा मरणम् इति। आहारशक्तिश्च इति। आहारशक्तिरभ्यवहरणशक्त्या जरणशक्त्या च परीक्षा बलायुषी हि आहारायत्ते। व्यायामशक्तिश्च इति। व्यायामशक्तिरपि कर्मशक्त्या परीक्षा कर्मशक्त्या हि अनुमीयते बलत्रैवेद्यम्। वयतश्च इति। कालप्रमाणविशेषापेक्षुना हि शरीरावस्था वयो अभिधीयते। तद्वयो यथा स्थूलभेदेन त्रिविधं बालं मध्यम जीर्णमिति। तत्र बालं परिपक्वधातुम् अजातव्यञ्जनं सुकुमारम् अक्लेशसहम् असम्पूर्णबालं बलं श्लेष्मधातु प्रायम् आ16 वर्षं विवर्धमानधातु गुणं पुनः प्रायेण अनवस्थितसत्त्वम् आ30 वर्षम् उपदिष्टं मध्यं पुनः समत्वगत बलवीर्य पौरुष पराक्रम ग्रहणधारण स्मरण वचन विज्ञान सर्वधातुगुणं बल स्थिति अवस्थितं सत्वम् अवशीर्यमाण धातुगुणं पित्तधातु प्रायमाषष्टिर्वम् उपदिष्टम्। अतः परम हीयमान धातुव इंद्रिय बल वीर्य पौरुष पराक्रम ग्रहण धारण स्मरण वचन विज्ञानं भ्रश्यमान धातुगुणं वायु धातु प्राप्यं क्रमेण जीर्णमुच्यते आवर्षशतं वर्षशतं खलु आयुषः प्रमाणमस्मिन् काले सन्ति च पुनरधिकेन ऊनवर्ष शतजीवितनो अपि मनुष्याः तेषां विकृतिर्वर्जैः प्रकृत्यादि बलविशेषैर आयुषो लक्षणतश्च प्रमाणम् उपलभ्य वयस्स्त्रीत्वं विभजेत्। एवं प्रकृत्यादीनां विकृतिर्वर्जानां भावानां प्रवरमध्य अवरविभागेन बलविशेषं विभजेत्। विकृति बलत्रैविध्येन तु दोषबलं त्रिविधम् अनुमीयते। ततो भैषज्यस्य तीक्ष्ण मृदु मध्य विभागेन त्रैविध्यं विभजस्य यथा दोषं भैषज्यम् अवचारस्य इति।
आयुषः प्रमाणज्ञान हेतोः पुनर् इन्द्रियेषु जातिसूत्रे च लक्षणान् उपदेक्ष्यन्ते। कालः पुनः संवत्सरश्च आतुरावस्था च तत्र संवत्सरो द्विधा त्रिधा षोडा द्वादशधा भूयश्चाप्यातः प्रविभज्यते तत्तत् कार्यम् अभिसमीक्ष्य अत्र खलु तावत् षोडा प्रविभज्य कार्यम् उपदेक्ष्यते। हेमन्तो ग्रीष्मो वर्षाश्चैति शीत उष्ण वर्षलक्षणास्त्रय ऋतवो भवन्ति तेषाम् अन्तरेषु इतरे साधारणलक्षणास्त्रय ऋतवः प्रावृट् शरद्वसन्ता इति प्रावृट् इति प्रथमा प्रवृष्टः कालः तस्यानुबन्धो हि वर्षः। एवमेते संशोधनम् अधिकृत्य षट् विभज्यन्ते ऋतवः। अत्र साधारणलक्षणेषु ऋतुषु वमनादीनां प्रवृत्तिर्विधीयते निवृत्तिरिति इतरेषु साधारणलक्षणा हि मन्दशीत उष्ण वर्षत्वात् सुखतमाश्च भवन्त्य विकल्पकाश्च शरीर औषधानाम् इतरे पुनरत्यर्थशीत उष्ण वर्षत्वात् दुःखतमाश्च भवन्ति विकल्पकाश्च शरीर औषधानाम्। तत्र हेमन्ते हि अतिमात्र शीत उपहतत्वात् शरीर असुखोपपन्नं भवति अतिशीतत्वादात्मात् मतीत दारुणीभूतम् अवबद्ध दोषञ्च भेषजं पुनः संशोधनार्थम् उष्ण स्वभावम् अतिशीत उपहतत्वात् मंदवीर्यत्वम् आपद्यते तस्मात् तयोः संयोगे संशोधनम् अयोगोय उपपद्यते शरीरम् अपि च वातोपद्रवाय। ग्रीष्मे पुनः भृश उष्ण उपहतत्वात् शरीरम् असुखोपपन्नं भवति उष्णवात आतपाद्मातम् अतिशिथिलम् अत्यर्थ प्रविलीन दोषम् भेषजन पुनः संशोधनार्थम उष्ण स्वभावम उष्ण अनुगमनात् तीक्ष्णतर त्वम् आपद्यते तस्मात् तयोः संयोगे संशोधनम् अतियोगाय उपपद्यते शरीरम् अपि पिपासोपद्रवाय। वर्षासु तु मेघ जलावतते गुडार्क चंद्र तारे धाराकुले वियति भूमौ पंक जल पटल संवृतायाम् अत्यर्थोपकृन्न शरीरेषु भूतेषु विहतस्तु भावेषु च केवलम् एषु औषधग्रामेषु तोयदा अनुगतम् आरुत संसर्गात् गुरुप्रवृत्तीनि वमनादीनि भवन्ति गुरुसमुत्थानानि च शरीराणि तस्मात् मनादीनां निर्वृत्तिर्विधीयते। वर्षान्तेषु ऋतुषु न चेत् आत्यायिकं कर्म आत्यायिके पुनः कर्मणि कामं ऋतुं विकल्प्य कृत्रिम गुणोपाधानेन यथ ऋतु गुण विपरीतेन भेषजं संयोग संस्कार प्रमाण विकल्पेन उपपाद्य प्रमाण वीर्य समं कृत्वा ततः प्रयोजयेत् उत्तमेन यत्नेन अवहितः। आतुर अवस्थासु अपि तु कार्याकार्यं प्रति कालाकालसंज्ञा तद्यथा अस्याम् अवस्थाम् अस्य भेषजस्य कालः पुनरन्यस्य इति एतदपि हि भवत्यवस्था विशेषणः तस्मात् आतुरावस्थासु अपि हि कालाकालसंज्ञा तस्य परीक्षा मुहुर्मुहुर् आतुरस्य सर्वावस्था विशेषावेक्षणं यथावत् भेषज प्रयोगार्थं न हि अतिपतितकालम् अप्राप्तकालं वा भेषजम् उपयुज्यमानं यौगिकं भवति कालो हि भैषज्य प्रयोग पर्याप्तिम् अभिनिर्वर्तयति। प्रवृत्तिस्तु प्रतिकर्म समारंभाः तस्य लक्षणं भिषक औषध आतुर परिचारकाणां क्रिया समायोगः उपायः पुनर्भिषगादीनां सौष्ठवम् अभिविधानं च सम्यक् तस्य लक्षणं भिषगादीनां यथोक्त गुण संपद देशकाल प्रमाण सात्म्य क्रियादिभिश्च सिद्धिकारणैः सम्यक् उपपादितस्य औषधस्य अवचारणम् इति एवमेते दश परीक्ष विशेषाः पृथक् पृथक् परीक्षितव्या भवन्ति। परीक्षायास्तु खलु प्रयोजनं प्रतिपत्ति ज्ञानं प्रतिपत्तिर्नाम यो विकारो यथा प्रतिपत्ति व्यवस्थस्य तथा अनुष्ठान ज्ञानं यत्र तु खलु वमनादीनां प्रवृत्तिः यत्र च निवृत्तिः यद् तद्व्यास्ताः सिद्धिषु उत्तरम् उपदेक्ष्यामः। प्रवृत्ति निवृत्ति लक्षण संयोगे तु गुरुलाघवं संप्रधार्य सम्यक् अध्यवसेत् अन्यतर निष्ठायां सन्ति हि व्याधयः शास्त्रेषु उत्सर्ग अपवादैः उपक्रमं प्रति निर्दिष्टाः तस्मात् गुरुलाघवं संप्रधार्य सम्यक् अध्येसेत् इति उक्तम्। यानि तु खलु वमनादिषु भेषजद्रव्याणि उपयोगं गच्छन्ति तानु अनुव्याख्यास्यामः तद्यथा फलजीमूतक इक्ष्वाकु धामार्गव कूटज कृतवेधन फलानि फलजीमूतक इक्ष्वाकु धामार्गव पत्र पुष्पाणि आरग्वद वृक्षक मदन स्वादुकंटक पाठा पाटला शारंगेष्ठा मुर्वा सप्तपर्ड नक्तमान पिचुमर्द पटोल सुषवी गुरुची चित्रक सोमवल्क शतावरी द्वि पिशिगृ मूल कषायी मधुको कोविदार कर्बुदार निपल विदुल बिंबी क्षणपुष्पी सदापुष्पी प्रत्येक पुष्पाकषायश्च एला हरेणु प्रियंगु पृथ्विका
कुस्तुंबुरु तगरण नलद रिबेर तालिश उशीर कषायैश्र इक्षुकांडिक्षुवाली कादर्भ पोट गल कालंग कषायैश्र सुमना सा सौमनस्यानि हरिद्रा दारु हरिद्रा वृश्चिर पुनर्नवा महा सहा शूद्र सहा कषायेश्र शाल्मली शाल्मलिक भद्रपर्णे एलापर्ण्य उपोदिका दालक धन्वन राजादन उपचित्र गोपी शृंगाटिका कषायेश्र पिप्पली पिप्पली मूल चव्यक चित्रक शृंग बैर सर्षप फाणित क्षीर क्षार लवणोदकैश्र यथा लाभम यथेष्टम वापि उपसकृत्य वर्ती क्रिया चूर्ण अवलेह स्नेह कषाय मांसरस यवागुयुष कांबलिक क्षीर उपधेयान मोदकान्ययश्र भक्षय प्रकारान् विविधानि अनुविधाय यथार्हं वमनार्य दद्यात् विविधं वमनम् इति कल्पसंग्रह वमनद्रव्याणां कल्पम् येषां विस्तारेण उत्तरकालम् उपदेक्ष्यामः। विरेचनद्रव्याणि तु श्यामातिवृच्चतुरङ्गुल तिलवक महावृक्ष सप्तला शंखिनी दंती द्रवंतीनां क्षीरमूलत्वक पुष्प फलानि यथा योगम तैस्तैः क्षीरमूलत्वक पत्र पुष्प फलैः विक्लिप्ता विक्लिप्तैः अजगंधा अश्वगंधा जुंगगी शिरिणी नीलिनी क्लीतक कषायैश्च प्रकीर्या उदकीर्या मसूर विदल कंपिल्लक विडंग गवाक्षी कषायैश्च पीलू प्रियाला मृद्विका काश्मर्य परुषक बदर दाडिम अमलक हरितक बिबितक वृश्चिर पुनर्नवा विदारी गंधादि कषायैश्च सीधु सुरा सौवीरक तुषोदक मैरेयक मेदक मदिरा मधु मधुलक धान्य अम्लक कुवल बदर खर्जूर करकंदुभिश्र दधी दधिमंड उद्दभिद्विश्र गोमाहिष्य जाबीनां च क्षीरमूत्रेर यथालाभं यथेष्टं वापि अनुपसंस्कृत्य वर्तिक्रियाचूर्ण आसबलेह स्नेह कषाय मांसरस यूष कांबलिक यवागु क्षीर उपधेयान मोदकान्यांश भक्षयकारान् विविधांश योग अनुविधाय यथार्हं विरेचन आहार्य दद्याद् विरेचनम् इति कल्पसंग्रहो विरेचन द्रव्याणां कल्पम् येषां विस्तरेण यथावत् उत्तरकालम् उपदेक्ष्यामः। आस्थापनेषु तु भूयिष्ठकल्पानि द्रव्याणि यानि योगमुपयन्ति तेषु तेषु अवस्थान्तरेषु आतुराणां तानि द्रव्याणि नाम तु विस्तरेण उपदिश्यम् अन्यपरिसंख्ययानि सुरति बहुत्वात् इष्टश्च अनति संक्षेप विस्तर उपदेशस्तंत्रे इष्टं च केवलं ज्ञानं तस्माद् रसत एव अन्यत्र व्याख्यास्यामः। रस संसर्ग विकल्प विस्तरो हि येषाम् अपरिसंख्याः समवेतानां रसानाम् अंशांश बल विकल्प अति बहुत्वात् तस्माद् द्रव्याणां च एकदेशम् उदाहरणार्थं रसेषु अनुविभज्य रस एकैकशयेन च नामलक्षणार्थं षडास्थापनस्कन्धा रसतो अणुविभज्य व्याख्यास्यन्ते। यत्तु षड्विधम् अस्थापनम् एकरसम् इति आचक्ष्यते भिषजः तद् दुर्लभतमं संसृष्ट सभूयिष्ठत्वाद् द्रव्याणां तस्माद् मधुराणि मधुरप्रायाणि मधुरविपाकानि मधुरप्रभावानि च मधुरस्कन्धे मधुराणि एव कृतोपदेक्ष्यन्ते तथा इतराणि द्रव्याणि अपि तद्यथा जीवकर्षभकौ जीवन्ति वीरा तामलकी काकोली क्षीरकाकोली मुद्गपर्णी माशपर्णी शालिपर्णी पूष्णिपर्णी सनपर्णी मधुपर्णी मेधा महामेधा कर्कट शृंगी शृंगाटिका छिन्न रुहा छत्रा तिछत्रा श्रावणी महाश्रावणी सहदेवा विश्वदेवा शुक्ला शिरशुक्ला बलातिबला विदारी क्षीर विदारी शूद्रसहा महासहा ऋष्यगंधा अश्वगंधा वृश्चिराः पुनर्नवा बृहती कंटकारी उरुबुक मोरटः श्वदंश्रा संहर्षा शतावरी शतपुष्पा मधुकपुष्पी यष्टिमधु मधुलिका मृद्विका खर्जूरम परुषकम आत्मगुप्ता पुष्कर बीजम कशेरुकम राजकशेरुकम राजाधनम कतकम काश्मर्यम शीतपाक्योदन पाकी ताल खर्जूर मस्तक इक्षुर बालिका दर्भः कुशः काशः शाली गुंद्रेत्कटः क्षरमूलम राजक्षपकः ऋष्य प्रोक्ता द्वारदा भारद्वाजी वनत्र पुष्य भीरुपत्री हंसपादी काकनासिका कुलिंगाक्षी क्षीरवल्ली कपोलवल्ली कपोतवल्ली सोमवल्ली गोपवल्ली मधुवल्ली चैति एषाम् एवं विधानाम् अन्येषां च मधुरवर्ग परिसंख्यातानाम् औषधद्रव्याणां छेद्यानि खण्डश्च छेदितव्या भेद्यानि च अणुषो भेदयिता प्रक्षाल्य पानीयेन सुप्रक्षालितायां स्थाल्यां समावाप्य पयसा अर्धोदकेनाभ्यासिच्य साधेत् दर्व्या सततम् अवद्धघट्टयन् तदुपसृत्य भूयिष्ठे अंबसि गतरसस्व एव औषधेषु पयसु च अणुपदग्धे स्थालीमुपरुत्य सुपरिभूतं पयः सुखोष्णं घृततैलवसा मज्जा लवणफाणित उपहितं बस्तिं च
वातविकारिणे विधिज्ञो विधिवदत् दद्यात् शीतं तु मधुसर्पिभ्याम् उपसंसृज्य पित्तविकारिणे विधिवत् दद्यात् इति मधुरस्कन्धः। आम्र आम्रातक लकुच करमर्द वृक्षाम्ल आम्लवेतस कुवल बदर दाडिम मातुलुंग गंडीर आम्लक दंती कशितक तिंटिडिक दंतशठैर ऐरावतक कोशाम्र धन्वनानां फलानि पत्राणि च आम्रातकाश्मन्तक चांगेरीनां चतुर्विधानां चाम्लिकानां द्वयोश्च कोलयोश्च आमशुष्कयोर्द्वयोश्च शुष्क आम्लिकायोर् ग्राम्यारण्यो आसव द्रव्याणि च सुरासवीर तुषोदक मैरेयदक मैरेय मेदकम मदिरा मधुशुक्ति शिधु दधि दधि मंडोदव शिवध्वान्याद अम्लानि च एषाम् एवं विधानाम् अन्येषां च अम्लवर्ग परिसंख्यातानाम् औषधद्रव्याणां छेद्यानि खण्डच्छेदयितव्या भेद्यानि च अणुषो भेदयितव्या द्रवैः स्थाल्याम् अभ्यासिच्च साधयित्वा उपसंस्कृत्य यथावत् तैलम् आस्मज्जालवण फाणितोपहितं सुकोष्णं बस्तिं वातविकारिणे विधिज्ञो विधिवद्दद्यात् इति अम्लस्कन्धः। सैन्धव सौवर्चल काल बीड पाक्य अणुप कुप्य बालुकैर मौलक सामुद्र रोमक औद्भिद औषध पाटेयक पांशुजान्येवं प्रकाराणि चान्यानि लवणवर्ग परिसंख्यायतानि एतानि अम्लोपहितानि उष्णोदकोपहितानि वा स्नेहबन्ति सुखोष्णं बस्तिं वातविकारिणे विधिज्ञो विधिवदद्यात् इति लवणस्कन्धः। पिप्पली पिप्पली मूल हस्ति पिप्पली चव्यक चित्रक शृंग बेर मरीच अजमोदा आर्द्रक विडंग कुस्तुंबुरु पीलू तेजोवत्ते एला कुष्ठ भल्लातकस्ति हिंगू निर्यास किलीम मूल सर्षप लशुन करंज शिगुरु मधु शिगुरु खर पुष्प भूस्तृण सुमुख सुरस कुठेरक अर्जक गंडीर कालमाला कालमाला कपर नासक शवक फणिज्जक क्षारमूत्र पित्तानि इति एषाम् एवं विविधानां चान्येषां कटुवर्ग परिसंख्यातानाम् औषधानां द्रव्याणां छेद्यानि खण्डाच्छेदयित्वा भेद्यानि चाणुषो भेदयितव्या गोमूत्रेण सह साधयित्वा उपसंस्कृत्य यथावत् मधुतैल लवणोपहितं सुखोष्णं बस्तिं श्लेष्मविकारिणे विधिज्ञो विधिवत् दद्यात् इति कटुस्कन्धः। चंदन नलद कृतमाल नक्तमाल निंब तुम्बुरु कुटज हरिद्रा दारु हरिद्रा मुस्त मूर्वा किरात तिक्त कटुक रोहिणी त्रायमाणा कारवेल्लिका करीर करवीर केबुक कठिल्ल कवृष मंडूक पर्णी कर्कोटक वार्ता कुकर्षका कमाचिका काकोदंबरिका सुषबी अतिविषा पटोल कुलक पाठा गुळुची बेत्राग्र वेतस विकंकत कुलसोमवल्क सप्तपर्ण सुमना अर्क अवलगुज वचा तगर अगरु बालक उशिराणि इति एषाम् एवं विधानां चान्येषां तिक्तवर्ग परिसंख्यातानाम् औषधद्रव्याणां छेद्यानि छेदयित्वा भेद्यानि च अणुषो भेदयित्वा प्रक्षाल्य पाणियान् अभ्यासिच्च साधयित्वा एवं उपसंस्कृत्य यथावत् मधुतैल लवणोपहितं सुखोष्णं बस्तिं श्लेष्मविकारिणे विधिज्ञो विधिवत् दद्यात् शीतं तु मधुसर्पिभ्याम् उपसंसृज्य पित्तविकारिणे विधिज्ञो विधिवत् दद्यात् इति तिक्तस्कन्धः। प्रियंगो अनंत आम्रास्ति अंबष्टकी कट्वंगलोध्र मोचरस समंगा धातकी पुष्प पद्मा पद्मकेशर जंबा आम्र प्लक्ष वट कपीतन उदुंबर अश्वत्थ भल्लातक अस्ति अश्मंतक शिरीष शिंशप सोमवल्क तिंदुक प्रियाल बदर खदीर सप्तपर्ण अश्वकर्ण संदन अर्जुन इरिमेद एलवालुक परिपेलव कदंब शल्लकी जिंगिनी काश कशेरुकार राज कशेरुक कटवंश पद्मका शोक शाल धव सर्ज भुर्ज शणखर पुष्पापुर शमी माची कवर कतुंगाज कर्ण स्फुरजक बिभीत कुंभी पुष्कर बीज विसमृणाल ताल खर्जूर तरुणानि इति एषाम् एवं विधनां चान्येषां कषायवर्ग परिसंख्यातानाम् औषधद्रव्याणां छेद्यानि खण्डच्छेदयित्वा भेद्यानि चाणुषो भेदयित्वा प्रक्षाल्य पाणियेन अभिषिच्य साधयित्वा संस्कृत्य यथावत् मधुतैल लवणोपहितं सुकोष्णं बस्तिं श्लेष्मविकारिणे विधिज्ञो विधिवत् दद्यात् शीतं तु मधुसर्पिभ्याम् उपसंसृज्य पित्तविकारिणे दद्यात् इति कषायस्कन्धः। तत्र श्लोकः षड्वर्गाः परिसंख्याता
स एते रसभेदताः आस्थापनम् अभिप्रेत्य तान् विद्यात् सार्वयोगिकान् सर्वशो हि प्रणिहिताः सर्वरोगेषु जानता सर्वाज्ञोन्नान् नियच्छन्ति तेभ्यः स्थापनं हितं येषां येषां प्रशान्त्यार्थं येन परिकीर्तिताः द्रव्यवर्गा विकाराणां तेषां ते परिकोपकाः इत्येते षडास्थापनस्कन्धाः रसतो अनुभज्य व्याख्यायताः तेभ्यः भिषक् बुद्धिमान् परिसङ्ख्यातामपि यद्द्रव्यम् अयौगिकं मन्येत तत्तद् अपकर्षयेत् यदच्च अनुक्तम् अपि यौगिकं मन्येत तत्तद् विद्यात् वर्गमपि वर्गेण उपसंसृजेत् एकम् एकेकेन अनेकेन वा युक्तिं प्रमाणीकृत्य प्रचरणम् इव भिक्षुकस्य बीजम् इव कर्षकस्य सूत्रं बुद्धिमतम् अल्पम् अपि अनल्पज्ञानाय भवति तस्मात् बुद्धिमताम् ऊहापोह वितर्काः मन्दबुद्धेस्तु यथोक्त अनुगमनम् एव श्रेयः यथोक्तं हि मार्गाम् अनुगच्छन् भिषक संसादयति कार्यम् अनतिमहत्वाद्वा विनिपातयत्यन्य अतिरस्वात् अदौ उदाहरणस्ते इति। अतः परम अनुवासन द्रव्याणु अनुव्याख्यास्यामः अनुवासनं तु स्नेह एव स्नेहस्तु द्विविधः स्थावरात्मकः जंगमात्मकश्च तत्र स्थावरात्मकः स्नेहस्तैलं तैलं च तद्वयं तैलमेव कृतावद्योपेक्षामः सर्वस्तैलप्राधान्यात् जंगमात्मकस्तु वसामज्जा सर्पिरिति तेषां तैलवसामज्जसर्पिषां यथापूर्वं श्रेष्ठं वातश्लेष्मविकारेषु अनुवासनीयेषु यथोत्तरं तु पित्तविकारेषु सर्व एव वा सर्वविकारेषु अपि योगम् अनुपायन्ति संस्कारविधिवशाश् इति। शिरोविरेचन द्रव्याणि पुनरपामार्ग पिप्पली मरीच विडंग शिग्रु शिरीष तुम्बुरु पीलवाजाज मोदावारता की पृथ्वी क एला हरेणु का फलानी च सुमुख सुरस कुठेरक गंडीरक कालमालक पर्णा सक्षवक फणिज्जक हरिद्रा शृंगबेर मूलक लशुन तरकारी सर्षप पत्राणी च अर्कालर्क कुष्टानागदंती बचापा मार्ग श्वेता ज्योतिष्मती गवाक्षी गंडीर पुष्यवाक पुष्पी वृश्चिकाली वयस्था अतिविषा मूलानी च हरिद्रा शृंगबेर मूलक लशुन कंदाश्र लोध्र मदन सप्तपर्ण निंबार्क पुष्पाणी च देवदार्व गुरु सरल शल्लकी जिंगिन्य सन हिंगु निर्यासाश्र तेजोवती वरांगी गुदी शोभांजन क बृहती कंटकारित्वाच्चैति शिरोविरेचनं सप्तविधं फलपत्र मूलकंद पुष्प निर्यास्त्वगाश्रय भेदात् लवणकटु तिक्त कषायानि च इंद्रियोपशयानि तथा अपराणि अनुक्तानि अपि द्रव्याणि यथा योग्य विहितानि शिरोविरेचनार्थम् उपदिश्यन्त इति। तत्र श्लोकः लक्षणाचार्य शिष्याणां परीक्षा कारणञ्च यत् अध्यापन विधिं संभाष विधिरेव च षडभिरुणानि 50 वादमार्ग पदानि च पदानि 10 च अन्यानि कारणादीनि तत्त्वतः संप्रश्नशस्त्र परीक्षाद्यनेर्वकोवमनादिषु विषक्जितीये रोगाणां विमाने संप्रकाशिताः बहुविधम् इदमुक्तमर्थजातं बहुविध वाक्यविचित्रमर्थकान्तं बहुविध शुभ शब्दसन्धियुक्तं बहुविध वादनीसूदनं परेषाम् इमां मतिं बहुविध हेतु संश्रयां विध विज्ञवान् परमतावदसूदनीं न सज्जते परवचनमावर्देर्न शक्यते परवचनैश्रमर्धितुं दोषादीनां तु भावानां सर्वेषाम् एव हेतुमत् मानात् सम्यग् विमानानि निरुक्तानि विभागशाः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने रोगभिषक्जितीये विमानं नाम 8मो अध्यायः अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते अनेन अवधिना स्थानं विमानानां समर्थितम्। आतुरक्षास्तोत्र कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागापिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रमन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वां ते नमस्कृताः पान्तु त्वान् मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्या अभिरक्षतु
प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षुसूर्य दिशश्रोत्रे चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा आकाशं खाणिते पान्तु देहं तव वसुन्धरा वैश्वानरशिर पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एता देहे विशेषेण तव नित्या हि देवताः एतास्त्वां सततं पान्तु दीर्घमायुरावाप्नुहि स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वता स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रगाः पितामह कृता रक्षा स्वस्ति आयुर्वर्धतां तव ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यथा इति स्वाहा एतैर्वेदात्मकैर्मन्त्रैः कृत्या व्याधिविनाशनैः मयेव कृतरक्षस्त्वं दीर्घमायुरावाप्नुहि दीर्घमायुरावाप्नुहि दीर्घमायुरावाप्नुहि। धन्यवाद। आज समय के चलते हमने सिर्फ विमान स्थान का 8वां अध्याय लिया है पारायण में, और इस प्रकार से विमान स्थान संपूर्ण होता है। कल से हम शारीर स्थान की शुरुआत करने जाएंगे।